नमस्कारः। शिक्षाशास्त्री द्वितीयवर्षस्य समसामयिकभारतं शिक्षा च इति तृतीयपत्रस्य पाठ्यक्रमे अस्मिन् तृतीयायाम् अनिरतौ भवतां हार्दम् अभिनन्दनम्। वयम् अद्य 3.10.1 अर्थात् एतस्य तृतीयायाः अन्वितेः दशमं बिन्दुं वयम् आरब्धवन्तः आस्म। तस्य कश्चन भागः अवशिष्टः आसीत्। तमेव अवशिष्टं भागं 3.10.1 इति रूपेण अधुना पूरयामः। अत्र अनुप्रयुक्तमुख्यबिन्दवः केचन अवशिष्टाः आसन्। तत्र विद्यालयशिक्षायै संस्कृतेः प्रदत्ताः आसन्। 11-12 कक्षयोः संस्कृतविषयसमावेशः अर्थात् 10वीपर्यन्तं यदि बाहुल्येन संस्कृतम् अस्ति तर्हि 11-12 कक्षयोः मध्ये अपि संस्कृतस्य पाठनं भवेत्। तदर्थमपि अत्र संस्कृतिः आसीत्। संस्कृतेन संस्कृतशिक्षणं राष्ट्रीयमुक्तविद्यालयेषु अपि अर्थात् संस्कृतस्य शिक्षणं संस्कृतमाध्यमेन भवेत्। एतद् अन्यत्र तु भवेदेव, किन्तु राष्ट्रीयमुक्तविद्यालयेषु अपि एतस्य प्रवर्तनं भवेत्। सः विचारः अत्र कृतः अस्ति। विविधपाठ्यपुस्तकेषु भारतीयज्ञानसमावेशः अर्थात् विविधेषु पाठ्यपुस्तकेषु भारतीयज्ञानं यदस्ति तस्य समावेशः संस्कृतपाठ्यक्रमे भवेत्, येन अस्माकं समाजः तेन ज्ञानेन परिचितः भवेत्। एतदुद्दिश्य अपि अत्र विचारः कृतः अस्ति। द्विभाषासूत्रानुपालनम् अर्थात् त्रिभाषासूत्रस्य परिपालनं, द्विभाषासूत्रस्य अनुपालनमपि भवेत्। बीएड संस्कृतशिक्षणपद्धति प्रविधिप्रवर्तनम् अर्थात् बीएड एतत् शिक्षणं भवेत्, डीएड शिक्षणम् अपि भवेत्। संस्कृतशिक्षणपद्धतिप्रविधिप्रवर्तनं, संस्कृतशिक्षणपद्धति यत्र ऋकारदोषः, पद्धतिप्रविधिप्रवर्तनम् एतस्य अपि व्यवस्था भवेत्। पुनः उच्चशिक्षासंस्कृतेः यथा शोधक्षेत्र विश्वविद्यालयेषु च गुणवत्तानयनं द्विवर्षीयपाठ्यक्रमः। पुनः +2 के बाद अर्थात 12 कक्षायाः अनन्तरं बीएड डिप्लोमा इन इंडियन एजुकेशन मध्ये बीएड इति डिप्लोमा भवेत्। प्राथमिकविद्यालयेषु अध्यापनाय पाठ्यक्रमः यत्र प्रदत्तः स्यात् तादृशी व्यवस्था अपि यत्र भवेत्। अधुना येषां मातृभाषा संस्कृतम् अभवत् तेषां कृते माध्यमपुस्तकानि एनसीईआरटी अथवा राष्ट्रीयपुस्तकन्यासः अथवा मुक्तविश्वविद्यालयः अत्र तेषां कृते अन्यानि अपि पुस्तकानि यथा गणितं, समाजः, नागरिकशास्त्रं, विज्ञानम् एवम् अनेके विषयाः भवन्ति। ते विषयाः अपि तेषां कृते संस्कृतमाध्यमेन यदि भवन्ति तर्हि तद् भवितुमर्हति। कारणं बहूनाम् अधुना इदानीन्तनकाले मातृभाषा संस्कृतम् अस्ति। अनेके बालाः संस्कृतमाध्यमेन भाषितुं समर्थाः सन्ति, कुशलाः सन्ति। पारम्परिकशिक्षायै संस्कृतेः अर्थात् पारम्परिकशिक्षाव्यवस्थायै अपि संस्कृतेः प्रदत्ता यत् गुरुकुलानि भवेयुः। अन्यत् पारम्परिकरूपेण यत्र संस्कृतस्य शिक्षणं भवेत् सा व्यवस्था अपि भवेत्। तद् विद्यालयस्तरे भवेत्, माध्यमिकविद्यालयस्तरे अपि भवेत् इति विचारः अत्र प्रदत्तः अस्ति। शिक्षकप्रशिक्षणस्य अपि व्यवस्था क्रियेत। पुनः आदर्श संस्कृतमाध्यमिकविद्यालयस्थापना अपि भवेत्, यत्र आदर्शरूपेण संस्कृतस्य पाठनं भवेत्। तादृशः माध्यमिकस्तरः कश्चन निश्चितः भवेत्। तादृशानां माध्यमिकविद्यालयानां स्थापना भवेत् यत्र संस्कृतस्य आदर्शरूपं कश्चित् उद्भवेत्। वेदशिक्षा संस्कृतेः अर्थात् वेदशिक्षायाः अपि संस्कृतिः प्रदत्ता, यत्र वेदशिक्षायाः आधिक्येन पठनं भवेत्। एवं वेद अस्माकम् आर्षज्ञानगर्भः वेदराशयः एवं स्तुतिः एवं कथनं शास्त्रम् अस्माकम् आदिग्रन्थः वेदग्रन्थाः। अतः तत्र अपि प्रचारः भवेत्। मौखिकवेदपरम्परायाः डिजिटीकरणम् अपि भवेत्। वेदसार्वभौमिकता, पूर्वं तु नियमः आसीत् गुरुकुलं गत्वा तत्र शिक्षाप्राप्तिः भवेत् अथवा भवति स्म। अधुना सा व्यवस्था नास्ति। सर्वे अपि स्वतन्त्ररूपेण पठितुं शक्नुवन्ति। ज्ञानं न कस्यचित् विशिष्य वर्गस्य अथवा कस्य समुदायस्य, अपि तु सर्वस्य अपि अत्र
जन्म प्राप्तवतः मानवस्य अधिकारः यत् सः ज्ञानप्राप्तौ शिक्षां प्राप्तुम् अर्हति। अतः सर्वेषां कृते यदि वेदपठनस्य परम्परा अथवा व्यवस्था अथवा विचारः उत पद्धतिः का अस्ति इति यदि ऑनलाइन व्यवस्था भवति तदा सर्वेषां कृते अपि परिचयरूपेण एतत् भवितुमर्हति। ततः किमपि नूतनमपि उद्भवेत् इत्यपि विचारं कृत्वा एषः विचारः अत्र प्रस्तुतः अस्ति। पुनः प्रकाशनानुदानं प्रकाशनानां कृते अनुदानं भवेत्। प्रकाशनस्य कृते यदि संस्कृतक्षेत्रे किमपि प्रकाशनीयम् अनुदानस्य अभावः अस्ति तर्हि अनुदानस्य अभावः न भवेत्। पर्याप्तम् अनुदानं भवेत् येन नूतनप्रकाशनानि नूतनज्ञानम् अस्माकं समाजे उद्भवेत् आगच्छेत् प्रकाशितं भवेत्। पूर्वविद्यालय महाविद्यालय पुनरुद्धारः ये विद्यालयाः नष्टाः सन्ति यथा समाप्ताः सन्ति यत्र कक्षाः न भवन्ति पूर्वं पाठनं भवति स्म अद्यत्वे दृश्यते। अनेके संस्कृतमहाविद्यालयाः ये पूर्वं जीविताः आसन् अर्थात् यत्र पठनपाठनं प्रचलति स्म अद्यत्वे तत्र किमपि नास्ति मात्रं भवनमात्रम् अवशिष्टं छात्राः न सन्ति तस्मात् तेषामपि पुनरुद्धारः भवेत् तत्र प्रचार विस्तारः भवेत्। पाण्डुलिपि प्राच्ये शोधसंस्थान प्रोत्साहनं सम्पादन प्रकाशनम् अर्थात् पाण्डुलिपि ग्रन्थानां प्राच्ये शोधसंस्थान प्रोत्साहनम् अर्थात् पाण्डुलिपि ग्रन्थानां प्रकाशनाय अपि प्रोत्साहनं भवेत्। तेषां कृते यत्किमपि आर्थिक सामाजिक ये क्लेशाः सन्ति ते क्लेशाः तेषां दूरीभवेयुः। पाण्डुलिपिग्रन्थानां लोकोपकाराय प्रकाशनं सम्पादनं च भवेत्। शास्त्र संरक्षण योजना अर्थात भिन्न भिन्न एकैकं शास्त्रं यदि एकैकः रक्षति तर्हि शास्त्रस्य संरक्षणं भवति प्रचारः अपि भवति वृद्धिः अपि भवति संवर्धनं भवति। अतः शास्त्र संरक्षण योजना परियोजनाः अपि यदि चिन्तिताः स्युः तर्हि तदर्थमपि प्रोत्साहनम् अत्र विचारितम्। ज्ञानात्मक साहित्य अनुवाद परियोजना अर्थात ज्ञानात्मकं साहित्यं यस्यां कस्यामपि भाषायां स्यात् तस्य अनुवादः भवेत् संस्कृतेन तस्य अनुवादनं भवेत् येन संस्कृतजनाः अपि तत् पठितुं शक्नुयुः। संस्कृतक्षेत्रे अपि यदि तादृशं ज्ञानम् अस्ति यत् अन्यजनानां संस्कृतज्ञानकारणात् तत् पठितुं न शक्यते तर्हि तेषां कृते तस्य अपि प्रकारान्तरेण भाषान्तरेण अनुवादः भवेत् येन ते अपि जनाः संस्कृतज्ञानेन परिचिताः स्युः तत्प्रति संस्कृतं प्रति आकृष्टाः भवेयुः। ऑनलाइन डिजिटल माध्यमः ऑनलाइन माध्यमेन डिजिटलाइजेशन ग्रन्थानां भवेत् संस्कृतस्य भवेत्। इतोपि ये के अपि मार्गाः पद्धतयः नूतनं ज्ञानं विज्ञानं तत्र अस्ति तस्य अपि ऑनलाइन भवेत्। ग्रीष्मकालीन परियोजनाः ग्रीष्मकाले अवकाशाः भवन्ति अवकाशकाले समयस्य सदुपयोगं यथा कर्तुं शक्नुयाम तादृशः विचारः भवेत्। अवकाशकालाय विविधपाठ्यक्रमनिर्माणं भवेत्। ग्रीष्मकालीन अवकाशेषु किं किं भवितुमर्हति केचन वर्गाः भवितुमर्हन्ति विशिष्टशास्त्रवर्गाः भवितुमर्हन्ति विशिष्टप्रदर्शनी आयोजनं भवितुमर्हति विशिष्टसङ्गोष्ठयः भवितुमर्हन्ति आवासीयवर्गाः अपि भवितुमर्हन्ति शिक्षकप्रशिक्षणवर्गाः अपि भवितुमर्हन्ति। एवं भिन्नभिन्नपरियोजनां परिकल्प्य कार्यशालाः भवितुमर्हन्ति लेखनकार्यशालाः अपि भवितुमर्हन्ति। सः विचारः अपि अत्र प्रतिपादितः अस्ति अनुशंसितः अस्ति संस्तुतः अस्ति। अष्टादशी संस्कृत सतत विकासाय 18 परियोजनाः विजन एंड रोड मैप 10 वर्षीया भाविनी योजना 2015 संस्कृतस्य विकासाय दृष्टिः रूपरेखा च अर्थात् संस्कृत क्षेत्रे कीदृशी व्यवस्था भवेत् कीदृशः विकासः भवेत् विकासस्य दृष्टिः का भवेत् रूपरेखा कीदृशी भवेत् एतत् सर्वमपि विचार्य एतस्याः नाम अष्टादशी इति संस्थापितम्। एतस्य कारणम् 18 परियोजनाः अत्र संस्कृतस्य संवर्धनाय परिकल्पिताः चिन्तिताः सुसम्मताः सन्ति। समकालीन साहित्य परियोजना अर्थात संस्कृत विदुषां समकालीनः उपयोगः अधुना ये संस्कृत विद्वांसः उपलभ्यन्ते तेषां सदुपयोगं कृत्वा तेषां पार्श्वे ज्ञानराशि यः अस्ति तस्य सदुपयोगं कृत्वा तस्य संग्रहणं कृत्वा ऑनलाइन डिजिटलाइजेशन कृत्वा तस्य उपयोगं भविष्यकालाय सर्वदा सनातनत्वं नित्यनूतनं
चिरपुरातनं नित्यनूतनं सनातनम् अतः तेषां ज्ञानं शाश्वतरूपेण अग्रे भवेत् तादृशी व्यवस्थां परिकल्प्य काचित् व्यवस्था क्रियेत येन संस्कृतविदुषां तेषां मतेः उपयोगः अर्थात् तेषां बौद्धिकक्षमतायाः तेषां श्रमस्य तपसः वा प्रयोगः उपयोगः सदुपयोगः वा राष्ट्रकल्याणाय संस्कृतसंवर्धनाय भवेत्। एवं सान्ध्यकालीन योजनाः अपि चिन्तिताः स्युः। प्रौद्योगिकी अनुकूलन परियोजना प्रौद्योगिकक्षेत्रे यदि कश्चन विचारः अपेक्षितः तर्हि तत्र अपि अनुकूलता भवेत्। तादृश्यः परियोजनाः अपि स्युः। सङ्गणकशिक्षा अपि भवेत्। द्विवार्षिक संस्कृत पुस्तक मेला परियोजना 154 प्रकाशक भाग ग्रहणं 2011 बेंगलुरु नगरे पुस्तक मेला विशाल पुस्तक मेला भव्य पुस्तक मेला अभवत् यत्र 154 प्रकाशकाः आगत्य भागग्रहणं कृतवन्तः। आरम्भे तेषां चिन्तनम् आसीत् यत् संस्कृतपुस्तकानाम् आधिक्येन विक्रयणं न भवति, किन्तु तत्र आगत्य यदा तेषां द्वितीये दिने एव केषाञ्चित् तु प्रथमे दिने एव सर्वाणि पुस्तकानि समाप्तानि, तत्कालं सः सद्य एव व्यवस्थां कृत्वा बहूनि पुस्तकानि आनीय सर्वमपि भाण्डारं तेषां भाण्डागारं रिक्तम् अभवत्। तदा भव्यं तेषाम् अनुभवं श्रुत्वा एवं भिन्नभिन्नप्रकल्पाः अस्माभिः विचारितुं शक्नुवन्ते तेषाम् अनुभवः आसीत् यत् एतादृशम् अद्भुतं भव्यं किमपि पुस्तकविक्रयणं कदापि अस्माकं जीवनकाले न अभवत्। अतः तादृशं नूतनं चिन्तनं कृत्वा किमपि कर्तुं शक्यते। एवं समाज प्रापण परियोजनाः समाजपर्यन्तं संस्कृतसम्बद्धाः याः योजनाः सन्ति संस्कृतं समाजं प्रति कथं प्राप्नुयात् समाजे कथं तस्य प्रसारः भवेत् विस्तारः भवेत् तदर्थं याः काः अपि परियोजनाः भवितुमर्हन्ति तदपि सुचिन्त्यताम् इति विचारः अत्र कृतः अस्ति। शब्दावली परियोजना नूतन शब्दावली आधुनिक टेक्नोलॉजी युगे पूर्वतनकाले यदि एतादृश आधुनिकतकनीकी न आसीत् तदर्थं शब्दावली कीदृशी भवेत् के शब्दाः प्रयुञ्जेरन् सा व्यवस्था अपि यत्र चिन्त्येत। दुर्लभपुस्तक पुनः प्रकाशन परियोजना कानिचन पुस्तकानि सुदुर्लभानि सन्ति ये पूर्वं प्राप्यन्ते स्म किन्तु अधुना तद् ज्ञानं न प्राप्यते तदर्थं महान् क्लेशः परिश्रमः भवति प्राप्तिः न भवति तदापि अतः तादृशानां पुस्तकानामपि प्रकाशनं भवेत् तदर्थम् अनुदानं भवेत्। आवासीयप्रशिक्षणपरियोजनाः भवेयुः येन तत् एकत्र उपस्थाय 10, 12, 15 मासस्य वा प्रशिक्षणं भवेत्। अन्तर्जालसाहाय्यपरियोजना इंटरनेट द्वारा साहाय्यं कथं प्राप्तुं शक्नुमः तस्य अपि संस्कृतसंवर्धने सङ्गणकस्य किं योगदानं भवितुमर्हति एतत् सर्वमपि विचारणीयं। बालसाहित्ययोजना अपि काचित् भवेत्। संस्कृतपरियोजनामाध्यमेन योगः भवेत्। संस्कृतेन आयुर्वेदः संस्कृतपरियोजनामाध्यमेन जनाः संस्कृतेन युक्ताः भवेयुः। संस्कृतेन आयुर्वेदस्य पाठनं भवेत्। संस्कृतशिक्षावर्ष आयोजनम् एकस्मिन् वर्षे संस्कृतशिक्षावर्षस्य आयोजनम् एव भवेत्। संस्कृतविदुषाम् आह्वानं भवेत्। संस्कृतविद्यालय महाविद्यालयेषु ICT व्यवस्था इत्यादयः अनेके कार्यक्रमाः अत्र प्रदत्ताः सन्ति। अत्र भवतां कृते तु मात्रं विचारदृष्ट्या एव केचन अंशाः ततः स्थालीपुलाकन्यायेन प्रस्तुताः सन्ति। वयम् इतोपि तत्र गभीररूपेण विस्तृतरूपेण यदा समयं प्राप्नुमः परीक्षायाः परमपि यदि समयः प्राप्यते तदा अवश्यं विजन एंड रोड मैप 18 10-वर्षीया भाविनी संस्कृतयोजना इति अवश्यं पठिष्यामः इत्युक्त्वा अत्र विरम्यते। अग्रिमे पाठ्यांशे पुनः मिलामः। धन्यवादः, नमस्कारः, पुनः मिलामः।